शिव अष्टोत्तरशतनामावली। ओं शिवाय नमः, ओं महेश्वराय नमः, ओं शंभवे नमः, ओं पिनाकिने नमः, ओं शशिशेखराय नमः, ओं वासुदेवाय नमः, ओं विरूपाक्षाय नमः, ओं कपर्दिने नमः, ओं नीललोहिताय नमः, ओं शंकराय नमः, ओं शूलपाणये नमः, ओं कट्वांगिने नमः, ओं विष्णुवल्लभाय नमः, ओं शिपिविष्टाय नमः, ओं अंबिकानाथाय नमः, ओं श्रीकंठाय नमः, ओं भक्तवत्सलाय नमः, ओं भवाय नमः, ओं सर्वाय नमः, ओं त्रिलोकेशाय नमः, ओं शितिकंठाय नमः, ओं शिवप्रियाय नमः, ओं उग्राय नमः, ओं कपालिने नमः, ओं कामारये नमः, ओं अंधकासुरसूदनाय नमः, ओं गंगाधराय नमः, ओं ललाटाक्षाय नमः, ओं कालकालाय नमः, ओं कृपानिधये नमः, ओं भीमाय नमः, ओं परशुहस्ताय नमः, ओं मृगपाणये नमः, ओं जटाधराय नमः, ओं कैलासवासिने नमः, ओं कवचिने नमः, ओं कठोराय नमः, ओं त्रिपुरांतकाय नमः, ओं वृषांकाय नमः, ओं वृषरूढाय नमः, ओं भस्मोद्दुलितविग्रहाय नमः, ओं सोमप्रियाय नमः, ओं सर्वमयाय नमः, ओं त्रयीमूर्तये नमः, ओं मनीश्वराय नमः, ओं सर्वज्ञाय नमः, ओं परमात्मने नमः, ओं सोमसूर्याग्निलोचनाय नमः, ओं हविषे नमः, ओं यज्ञमयाय नमः, ओं सोमाय नमः, ओं पंचवक्त्राय नमः, ओं सदाशिवाय नमः, ओं विश्वेश्वराय नमः, ओं वीरभद्राय नमः, ओं गणनाथाय नमः, ओं प्रजापतये नमः, ओं हिरण्यरेतसे नमः, ओं दुर्दर्शाय नमः, ओं गिरीशाय नमः, ओं गिरीशाय नमः, ओं अनघाय नमः, ओं भुजंगभूषणाय नमः, ओं भर्गाय नमः, ओं गिरिधन्वने नमः, ओं गिरिप्रियाय नमः, ओं कृतिवाससे नमः, ओं पुरारातये नमः, ओं भगवते नमः, ओं प्रमादाधिपाय नमः, ओं मृत्युंजयाय नमः, ओं सूक्ष्मतनवे नमः, ओं जगद्व्यापिने नमः, ओं जगद्गुरवे नमः, ओं व्योमकेशाय नमः, ओं महासेनजनकाय नमः, ओं चारुविक्रमाय नमः, ओं रुद्राय नमः, ओं भूतपतये नमः, ओं स्थाणवे नमः, ओं महरुध्नाय नमः, ओं दिगंबराय नमः, ओं अष्टमूर्तये नमः, ओं अनेकात्मने नमः, ओं सात्विकाय नमः, ओं शुद्धविग्रहाय नमः, ओं शाश्वताय नमः, ओं खंडपरशवे नमः, ओं अजाय नमः, ओं पाशविमोचकाय नमः, ओं मृडाय नमः, ओं पशुपतये नमः, ओं देवाय नमः, ओं महादेवाय नमः, ओं अव्ययाय नमः, ओं हरये नमः, ओं पूषदन्तभिदे नमः, ओं अव्यग्राय नमः, ओं दक्षद्वरहराय नमः, ओं हराय नमः, ओं भगनेत्रभिदे नमः, ओं अव्यक्ताय नमः, ओं सहस्राक्षाय नमः, ओं सहस्रपादे नमः, ओं अपवर्गप्रदाय नमः, ओं अनंताय नमः, ओं तारकाय नमः, ओं परमेश्वराय नमः। इति श्री शिव अष्टोत्तर शतनाम पूजा संपूर्णम्।